and as a promise that they will carry forward this tradition for many, many years. Thank you. Talk about there's a life behind it. Come back and stand in line. जय श्रीनारायण जय श्रीनारायण ओम गुरु ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् तस्मै श्री गुरवे नमः हरे राम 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 हरे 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 कृष्ण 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 हरे हरे शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदभद्राद्याः पारिषद्याः परस्यतं विघ्नं विघ्नन्ति सततं विश्वक्सेनं तमाश्रये सरसिजनयने सरोजहस्ते धवलतरां शुभगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे ध्रुवनभूतिकरि प्रसीद मह्यम् ॐ भगवन्नारायणाभिमतानुरूपस्वरूपरूप गुणमिव वैश्वर्यशीलान्यनवधिकातिशय असङ्ख्येय कल्याणगुणगणां पद्मवनालयां भगवती श्रियं देवीं नित्यानपाहिनीं निरवध्यां देवदेव दिव्यमहिषीम् अखिलजगन्मातरम् अस्मन्मातरम् असरण्यशरण्याम् अनन्यशरणः शरणमहं प्रपद्ये जय श्रीनारायण